श्री शिव सहस्रनाम स्तोत्रम् ध्यानम् वंदे शंभुमुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नकभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशांकवन्निनयनं वंदे मुकुंदप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शंकरं कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वतीवामभागं सदाशिवं रुद्रमनंतरूपं चिदंबरेशं हृदि भावयामि नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्रिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाय सांबाय सगनाय ससूनवे सनंदिने सगंगाय सवृषाय नमो नमः महादेवं महेशानं महेश्वरमुमापतिं महासेन गुरुं वंदे महाभयनिवारणं ऋणरोगादि दारिद्र्य पाप क्षुदपमृत्यवः भयक्रोध मनः क्लेशा नश्यन्तु मम सर्वदा करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो महादेव नमस्तेस्तु मन्मथारे नमोस्तुते अमृतेश नमस्तुभ्यं आश्रितार्थ प्रदायिने वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिरा प्राञ्जलिः प्राग विप्रर्षिर्नाम सागस्रमादितः उपमन्युरुवाच ब्रह्म प्रोक्तैर्ऋषि प्रोक्तैर्वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा दण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं स्तोत्रं ब्रह्म प्रोक्तैः सनातनम् वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम् न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादि मध्यमान्तानि गम्यन्ते न सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कात्स्नेन माधव किन्तु देवस्य मगतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादातस्य धीमतः
अप्राप्य तु ततो नुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातस्तुतो वै स तदह मया अनादिनिधनस्यागं जगद्योतेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्षाम्यव्यक्तयोः निनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां चयं कृष्ण यदुक्तं पद्मयोनिना दशनाम सहस्राणि याण्याह प्रपितामहः तानि निर्मत्स्य मनसा दध्नो धृतमिवो धृतम् गिरे सारं यथा हेम पुष्पसारं यथा मधु घृदात् सारं यथा मण्डं तथैतत्सारमुद्धृतम् सर्वपापापहमिदं चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धया नास्तिकाय च नाश्रद्धवानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम् सकृष्णनरकं याति सह पूर्वैः सहात्मजैः इदं ध्यानमिदं योगम् इदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रगस्यमिदमुत्तमम् यं ज्ञात्वा ह्यन्तकालेऽपि गच्छेत परमां गतिम् पवित्रं मङ्गलं ध्येयं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप तेन तण्डीकृताभवत् स्वर्गाश्चैवात्र भूलोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म परानामपि यत्परम् तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवः ऋषीणामपि यस्त्रिषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि ॐ स्थिरस्तानुः प्रभुर्भीमः प्रवरो वरदो वरः
सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटे चर्मी शिखंडे च सर्वांगः सर्वभावनः हरश्च हरिनाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खेचरो गोचरोर्धनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रसूर्यः शनिकेतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो लयः कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रवाणम् परमम् तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशभागस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासाः कामयेव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलधरो धन्वी बाणहस्तः कपालवान् शतघ्नी अशणी खड्गी पट्टसी सायुधि महान् श्रवहस्तस्वरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटश्चिरवासाश्च रुद्रः सेनापतिर्विभुः नक्तञ्चरोहश्चरश्च तिग्ममन्यः सुवर्चसः गजघादैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानाथः सर्वकामश्चतुष्पथः निशाचरः प्रेदराजो भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपःशूरो नित्यो नीहो निरालयः सहस्रहस्तो विजयो व्यवसायो ह्यतन्त्रितः अमर्षणो मर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसभो मध्यमस्तथा
तेजोपहारी बलः मुदितो अजितो वरः गंभीर घोषो गंभीरो गंभीर बलवाहनः न्यग्रोधरूपो न्यग्रोधदृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशनः सहायश्च प्रशान्तात्मा हुताशनः उग्रतेज महातेज जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखे मुंडे जटे ज्वाले मूर्तिजो मूर्धगो बले वैष्णव प्रजवीताले खेले कालकटंकटः नक्षत्र विग्रह मतिर्गुण बुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभाग सर्वतो मुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेघजो बलचारी च महीचारी स्तुतस्तथा सर्वतूर्यविनोदी च सर्ववाद्यपरिग्रहः व्यालरूपो गुहावासी ग्रहमाली तरङ्गवित् त्रिदशः कालदृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणाम् युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहकर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपभृत् सर्वकामवरश्चैव सर्वदः सर्वतो मुखः आकाशनिर्विरूपश्च निपाति ह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिसुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिण उदङ्मुखः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसमो नित्यमाश्रितपूजितः
ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दि नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासश्च सङ्कल्पः गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरम् परमम् ब्रह्म बलवान् शक्त एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषभः शङ्करो नित्यवर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्ति भागश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णसुवर्णश्च इन्द्रियम् सर्वदेहिनाम् महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृणालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहणो स्नेहणश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतरणलो वायुवागणः गण्डले मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामिते क्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कणकः काञ्चनच्छविः नाभिर्नन्दकरो भावः पुष्करस्थपतिस्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तम् कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः
आश्रमस्तः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्टोऽयम्बुजालसुनिश्चलः कपिलः कपिशः शुक्लः आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः परश्वथायुधो देवो ह्यणुकारी सुबान्धवः तुम्बवीणो महाक्रोधो ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धनः कर्ता सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करश्चन्द्रशेखरः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्र्यो निलाभश्च चेकितानो हविस्तथा अजैकपाच्च कापाले त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरर्यमासविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलो नलः बलवान् सोपशान्तश्च पुराणः पुण्यसञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषाम् प्राणिनाम् पतिः देवदेव सुखासक्तः सत सत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बहुलश्चन्दनच्छदः सारग्रीवो महाजत्रुः अलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनुन्दितः वर्धितः सर्वभूतानाम् निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गङ्गाधरः सुवासश्च तपः सक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधिपतिखेचरः
संयोगो वर्धनो वृद्धो ह्यति वृद्धो गुणाधिकः नित्य आत्मा सहायश्च देवा सुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारे विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नभूतो रक्ताङ्गो महार्णवनिपाणवित् मूलम् विशालो ह्यमृतो व्यक्ताव्यक्तस्तपो निधिः आरोहणोऽधरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पातः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहरिसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सह निवेदनः सुखा जातः सुगन्धारो महाधनुः गन्धमाले च भगवानुत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाले ऊर्ध्वसंहननो महान् छत्रम् सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रम् त्रिककुण्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्नेपाशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपश्चैकात्मा तिग्मतेजा स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिर्वातरम्हा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्वी वलमौलिः पिनाकभृत् उमापतिरुमाकान्तो जाह्नवीभृदुमाधवः वरो वरार्हो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुःश्वेतपिङ्गलः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतः संवत्सरो मासः पक्षः सङ्ख्यासमापणः
कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिंगमाद्यः सुनिर्गमः सदसद्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवः उद्भेत्रिविक्रमो वैद्यो विरजो नीरजो मरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो प्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावणः शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रतादिवः परं ब्रह्म भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् यथा प्रधानं भगवानिति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोतव्यमर्च्यं वन्द्यं च कस्तोष्यति जगत्पतिम् भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य सुतो मतिमतां वरः शिवमेभिस्तु वन्देवं नामभिः पुष्टिवर्धनः नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेव स्तुष्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानं परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामिततेजसः शयाना जाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तस्तूयमाणाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते
उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतद्देवेषु दुष्प्रापं मनुष्येषु तु किं पुनः निर्विघ्ना निर्मला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम् येन यान्ति परां सिद्धिं तद्भागवत चेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवत्सलो देव संसारात्तान् समुद्धरेत् एवमन्ये निकुर्वन्ति देवा संसारमोहनम् मनुष्याणां हृदे देवं नान्या शक्तिस्तवो बलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासासुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुध्येत ब्रह्मशङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ते ये एकभक्त्या तु शङ्करम् या गतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तथा स्तवमेणं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्धमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्तं तण्डिना ब्रह्म सद्मणि तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्रागमाधव नारायणाय साध्याय मनुरिष्टाय धीमते यमाय प्राग भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवानाह वैवस्वतो यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्यहममित्रघ्न सवं दद्याम् ह्यविश्रुतम् स्वर्ग्यमारोग्यमायुष्यं धन्यं वेदेन संवितम् नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचा यातु धानां वा गुह्यकाबुजगः अपि यः पठेत् प्रयतः प्रातः ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षं तु सोऽश्वमेधफलं लभेत् इति श्रीशिवसहस्रनामस्तोत्रम् सम्पूर्णम्। श्रीशिवाष्टोत्तरशतनामस्तोत्रम् शिवो महेश्वरः शम्भुः पिनाकीशशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः
भवः सर्वस्त्रिलोकेशशितिकण्ठशिवा प्रियः उग्रः कपाली काबारिरन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढो भस्मो धूलित विग्रहः सामप्रियस्वरमयस्त्रिजी मूर्तिरणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्तानुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः भगनेत्रभिदव्यक्तः दक्षाध्वरहरो हरः पूषदन्तभिदव्यग्रो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम् इति श्रीशिवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। बिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं होष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्ग
प्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च संधानं एकबिल्वं शिवार्पणम् अखंडबिल्वपत्रं च अयुतं शिवपूजनं कृतं नामसहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवं च नन्दिवाहनमेव च भस्मलेपन सर्वांगं एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रं च एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनां एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्मपापाणि एकबिल्वं शिवार्पणम् बिल्वस्तोत्रमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं च कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् उमामहेश्वरस्तोत्रम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपुरुधराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् वृषवागणाभ्याम्
विरिञ्चि विष्णुन्द्र सुपूजिताभ्याम् विभूतिपाटीरविलेपनाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुक्षैरभिवन्दिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषताभ्याम् पञ्चाक्षरी पञ्चररञ्जिताभ्याम् प्रपञ्चसृष्टिस्थितिसंहृताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्कालकल्याणवपुरुधराभ्याम् कैलाशशैलस्थितदेवताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसंभृताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्दुवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुकाम्बुजाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् शोभावती शान्तवतीश्वराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयी रक्षणबद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्याम् भक्त्या पठे द्वातशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरन्ते शिवलोकमेति उमामहेश्वरस्तोत्रं सम्पूर्णम्।